श्रीमान वेंकटनाथार्य कवितार्किककेसरी वेदांताचार्यवर्यो मे सन्निधत्तां सदा हृदि। यं प्रव्रजन्तमनुपेदमपेदकृत्यं द्वैपायनो विरहकातरः जुहाव पुत्रेति तन्मयतया तरवोऽभिनेतुः तं सर्वभूतहृदयं मुनिमानदोऽस्मि। श्रीमद् भागवतम भागवत महात्म्यम இரண்டாவது அத்தியாயம். நாரதர் பக்தியினுடைய துன்பத்தை துடைக்க முயற்சித்தார். ஸ்ரீ நாரத உவாச்ச वृथा केधयसि भाले अहो चिन्तातुरा कथम् श्रीकृष्णचरणाम्भोजं स्मर दुःखं गमिष्यति। द्रौपदी च परित्राता येन कौरवकश्मलात् पालिता गोपसुन्दर्यः स कृष्ण क्वापि नो गतः। त्वं तु भक्तिप्रिया तस्य सततं प्राणतोऽधिका त्वयाहूतस्तु भगवान् याति नीचगृहेष्वपि। सद्यादित्रियुगे भूत वैराग्यौ मुक्तिसाधकौ कलौ तु केवला भक्तिर् ब्रह्म सायुज्यकारिणी इति निश्चित्य चिद्रूपः सद्रूपां त्वां ससर्जः परमानन्द चिन्मूर्तिः सुन्दरीं कृष्णवल्लभाम्। बद्ध्वाञ्चलिं त्वया पृष्टं किं करोमीति चैकथा त्वां तदाज्ञापयत् कृष्णो मद्भक्तान् पोषयेति च। अङ्गीकृतं त्वया दत्वै प्रसन्नो भूधरिस्तथा मुक्तिं दासीं तथौ तुभ्यं ज्ञानवैराग्यकाविमौ पोषणं स्वेन रूपेण वैकुण्ठे त्वं करोषि च। भूमौ भक्तविपोषाय छायारूपं त्वया कृतं मुक्तिं ज्ञानं विरक्तिं च सह कृत्वा कथा भुवि कृतादित्वा परस्यान्तं महानन्देन संस्थिता कलौ मुक्तिक्षयं प्राप्ता वागन्धामयपीडिता त्वदाज्ञया गता शीघ्रं वैकुण्ठं पुनर्येव सा। स्मृता त्वयापि चात्रैव मुक्तिरायाति याति च पुत्रीकृत्य त्वयेमौ च पार्श्वे स्वस्यैव रक्षितौ उपेक्षादकलौ मन्धौ वृद्धौ जातौ सुतौ तव तथापि चिन्तां मुञ्च त्वम् उपायं चिन्तयाम्यहम्। कलिना सदृशः कोऽपि युगो नास्ति वरानने तस्मिन् त्वां स्थापयिष्यामि गेहे गेहे जने जने अन्यधर्मां तिरस्कृत्य पुरस्कृत्य महोत्सवान् तथा नाहं हरेर्दासो लोके त्वां न प्रवर्तये। वधन्विताश्च ये जीवा भविष्यन्ति कलाविह पापिनोऽपि गमिष्यन्ति निर्भयं कृष्णमन्दिरम्। येषां चित्ते वसेत् भक्तिः सर्वथा प्रेमरूपिणी न ते पश्यन्ति कीनाशं स्वप्नेऽप्यमलमूर्तयः। न प्रेदो न पिशाचो वा राक्षसो वासुरोऽपि वा भक्तियुक्तमनस्कानां स्पर्शनेन प्रभुर्भवेत्। न तपोभिर्न वेदैश्च न ज्ञानेनापि कर्मणा हरिर्हि साध्यते भक्त्या प्रमाणं तत्र गोपिकाः। नृणां जन्म सहस्रेण भक्तौ प्रीतिर्हि जायते कलौ भक्तिः भक्त्या कृष्णः पुरस्थितः। भक्तिद्रोहकरा ये च ते शीदन्ति जगत्त्रये दुर्वासा दुःखम् आपन्नः पुरा भक्तविनिन्दकः। अलं व्रतैरलं तीर्थैरलं योगैरलं मकैः अलं ज्ञानकथालापैर् भक्तिर्येकैव मुक्तिधा। श्रीश्रुत उवाच इति नारदनिर्णीतं स्वमाहात्म्यं निशम्य सा सर्वाङ्गपुष्टिसंयुक्ता नारदं वाक्यमब्रवीत्। भक्तिर्उवाच अहो नारद धन्योऽसि प्रीतिस्ते मयि निश्चला
न कदाचित् विमुञ्चामि चित्ते स्थास्यामि सर्वथा कृपालुना त्वया साधु मध्वाताद्वंसिताक्षणात् पुत्रयोश्चेतना नास्ति ततो भोतय भोतय श्रीसुत उवाच तस्या वचः समाकर्ण्य कारुण्यं नारदो गतः तयोर्बोधनमारेभे कराग्रेण विमर्दयन् मुखं संयोज्य कर्णान्ते शब्दम् उच्चैः समुच्चरन् ज्ञानप्रबुध्यतां शीघ्रं ते वैराग्यप्रबुध्यताम् वेदवेदान्तघोषैश्च गीतापाठैर्मुहुर्मुहुः बोध्यमानौ तदा तेन कथञ्चित् चोदितौ फलात् नेत्रैरनवलोकन्तौ जृम्बन्तौ सालसाबुभौ भगवत्फलितौ प्रायः शुष्ककाष्ठसमाङ्गगौ क्षुच्छामौलौ निरीक्ष्यैव पुनः स्वापपरायणौ ऋषिश्चिन्तापरो जातः किं विधेयं मयेति च अहो निद्रा कथं याति वृद्धत्वं च महत्तरम् चिन्तयन् इति गोविन्दं स्मारयामास भार्गव व्योमवाणी तथैवाभूत् मारुषे खिद्यताम् इति उद्यमः सफलस्तेयं भविष्यति न संशयः एतदर्थं तु सत्कर्म सुरक्षे त्वं समाचर तत्ते कर्माभिदास्यन्ति साधवः साधुभूषणाः सत्कर्मणि कृते तस्मिन् स निद्रावृत्तधानयोः गमिष्यति क्षणात् भक्तिः सर्वतः प्रसरिष्यति इत्यकाशवचः स्पष्टं तत्सर्वैरपि विश्रुतं नारदो विस्मयं लेभे नेदं ज्ञातम् इति ब्रुवन् श्रीनारद उवाच अनन्याकाशवाण्यापि गोप्यत्वेन निरूपितं किं वा तत्साधनं कार्यं येन कार्यं भवेत् तयोः वा भविष्यन्ति सन्तस्ते कथं दास्यन्ति साधनं मयात्र किं प्रकर्तव्यं यदुक्तं व्योमभाषया श्रीसूत उवाच तत्र द्वावपि संस्थाप्य निर्गतो नारदो मुनिः तीर्थं तीर्थं विनिष्क्रम्य पृच्छन्मार्गे मुनीश्वरान् वृद्धान्तः श्रूयते सर्वैः किञ्चिन्निश्चित्य नोच्यते असाध्यं केचन प्रोचुः दुर्ज्ञेयम् इति चापरे मूकीभूतास्तधान्ये तु कियन्तस्तु पलायिताः हाहाकारो महानासीत् त्रैलोक्ये विस्मयावहः वेदवेदान्तघोषैश्च गीतापाठैर्विभूतितं भक्तिज्ञानविरागाणां नोददिष्टत्रिकं यथा उपायो नापरोऽस्तीति कर्णे कर्णे जपज्ञानाः योगिनो नारतेनापि स्वयं न ज्ञायते तु यत् तत्कथं शक्यते वक्तुम् इतरैरिह मानुषैः एवं ऋषिगणपृष्टैः निर्नियोक्तं दुरासतम् ततश्चिन्तादुरस्सोत पदरीवनम् आगतः तपश्चरामि छात्रेति तदर्थं कृतनिश्चयः तावत्तदर्श पुरतः सनगातीन् मुनीश्वरान् कोटिसूर्यसमाभासान् उवाच मुनिसत्तमः श्रीनारद उवाच इदानीं भूरिभाग्येन भवद्भिः शङ्कमोऽभवत् कुमारा ब्रुवतां शीघ्रं कृपां कृत्वा ममोपरि भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुताः पञ्चहायनसंयुक्ताः पूर्वेषाम् अपि पूर्वजाः सदा वैकुण्ठनिलया हरिकीर्तनतत्पराः लीलामृतरसोन्मत्ताः तथा मात्रैकजीविनः हरिशरणमेवं हि नित्यं येषां मुखे वचः अतः कालसमादिष्टा जरायुष्मान् न बाधते येषां भ्रूभङ्गमात्रेण द्वारपालौ हरे पुरा भूमौ निपतितौ सत्यो यत्कृपादः पुरं गतौ अहो भाग्यस्य योगेन दर्शनं भवताम् इह अनुग्रहस्तु कर्तव्यो मयि दीने दयापरैः अशरीरकिरोक्तं यत् तत्किं साधनम् उच्यताम् अनुष्ठेयं कथं तावत् प्रब्रुवन्तु सविस्तरम् भक्तिज्ञानविरागाणां सुखमुत्पद्यते कथं
स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः। कुमारावुचुः मा चिन्तां कुरु देवर्षे हर्षं चित्ते समावह। उपाय सुखसाध्योऽत्र वर्तते पूर्व एव हि। अहो नारदधन्योऽसि विरक्तानां शिरोमणिः सदा श्रीकृष्णदासानाम् अग्रणीर्योगभास्करः। वही चित्रं न मन्तव्यं भक्त्यर्थम् अनुवर्तिनि। घटते कृष्णदासस्य भक्तेः संस्थापना सदा। ऋषिभिर्बहवो लोके पन्था न प्रकटीकृताः। श्रमसाध्याश्च ते सर्वे प्रायः स्वर्गफलप्रदाः। वैकुण्ठसाधकपन्थाः सतुकोऽभ्यो हि वर्तते तस्योपदेष्टा पुरुषः प्रायो भाग्येन लभ्यते। सत्कर्म तव निर्दिष्टं व्योमवाचा तु यत्पुरा तदुच्यते शृणुष्वाध्य स्थिरचित्तप्रसन्नधीः। द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च हेतुकर्मविसूचकाः। सत्कर्मसूचको नूनं ज्ञानयज्ञस्मृतो भूतैः। श्रीमद्भागवतालापः स तु गीतः सुखादिभिः। भक्तिज्ञानविरागाणां तद्घोषेण फलं महत्। रजिष्यति त्वयो कष्टं सुखं भक्तेर्भविष्यति। प्रलयं हि गमिष्यन्ति श्रीमद्भागवतध्वनेः। कलेर्दोषा इमे सर्वे सिंहशब्दात् मृगा इव। ज्ञानवैराग्यसंयुक्ता भक्तिप्रेमरसावहा प्रतिगेहं प्रतिजनं ततः क्रीडां करिष्यति। श्रीनारद उवाच वेदवेदान्तघोषैश्च गीतापाठैः प्रबोधितं भक्तिज्ञानविरागाणां नोददिष्टत्रिकं यथा। श्रीमद्भागवतालापात् तत्कथं बोधमेष्यति। तत्कथासुतवेदार्थः श्लोके श्लोके पदे पदे चिन्तन्तु संशयं ह्येनं भवन्तो मोघदर्शनाः। विलम्बो नात्र कर्तव्यः शरणागतवत्सलाः। कुमारावुचुः वेदोपनिषदां सारात् जाता भागवती कथा। अद्युत्तमा ततो भाति पृथग्भूता फलाकृतिः। आमूलाग्रं रसस्तिष्ठन् आस्तेन स्वाद्यते यथा। स भूयः सम्पृथग्भूतः फले विश्वमनोहरः। यथा दुग्धे स्थितं सर्पैर्न स्वादायोपकल्पते पृथग्भूतं हि तद्गव्यं देवानां रसवर्धनम्। इक्षूणाम् अपि मध्यान्तं शर्करा व्याप्य तिष्ठति। पृथग्भूता च सामिष्टा तथा भागवती कथा। इदं भागवतं नाम पुराणं ब्रह्मसंहितं भक्तिज्ञानविरागाणां स्थापनाय प्रकाशितम्। वेदान्तवेदसुस्नाते गीताया अपि कर्तरि परिदा भवति व्यासे मुह्यत्यज्ञानसागरे। तथा त्वया पुरा प्रोक्तं चतुश्लोकः समन्वितं तदीयश्रवणात् सद्यो निर्भातो भातरायणः। तत्र ते विस्मयखेन यतः प्रश्नकरो भवान् श्रीमद्भागवतं श्राव्यं शोकदुःखविनाशनम्। श्रीनारद उवाच यद्दर्शनं च विनिहन्त्यशुभानि सत्यः श्रेयस्तनोति भवदुःखतवातिथानां। निःशेषशेषमुखगीतकथैकपानाः प्रेम प्रकाशकृतये शरणं गतोऽस्मि। भाग्योदयेन बहुजन्म समर्जितेन सत्सङ्गमं च लभते पुरुषो यथा वै। अज्ञानहेतुकृतमोहमथान्तकार नाशं विदाय हि तदोदयते विवेकः। इति श्रीमद्पद्मपुराणे उत्तरकण्ठे श्रीमद्भागवतमाहात्म्ये कुमारनारदसंवादो नाम द्वितीयोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनम्। गोविन्द गोविन्द।